तटीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं नवन्नं तदाष्टमम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशो गजाननं द्वादशतानि नामानि त्रिसन्ध्यं न पठेन्न न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेतं पतिं स्रोतं षड्भिर्मासं फलं भवेत् सर्वं सरेण सिद्धिं च लभते नात्र संशय अष्टभयो ब्रह्मणे व्यस्य लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः